अभवत् प्रारब्धम्। भवतु भवताम्। लोचनम अनुसृत्य मंगलाचरणस्य पद्ये के ध्वनयः इति वक्तुं शक्यते। तत्र त्रिविधः ध्वनिः अस्ति। वस्तुरूपः, अलङ्काररूपः, भावः, भावध्वनिः, रसध्वनिः अपि वक्तुं शक्यते। एतत्तु अवबुद्धमेव एतद् वक्तुं न शक्यते। एवं स्वच्छ छायाया सितेन्दवः, अत्र स्वच्छ शब्दः स्वच्छ गुणस्य बोधकः वर्तते। अतः व्याख्यातं स्वच्छेन माने स्वच्छ गुणेन एवं च स्वच्छायया इति। पुनः अग्रे प्रतिपादितं विशेष रूपेण यत् प्रथमायां कारिकायां प्रयुक्तः इति शब्दः स्वरूपपरः इति पूर्वं व्याख्यातं, किन्तु सिद्धान्तः स्थापितः यत् अत्र इति शब्दः वाक्यार्थस्य परामर्शकः वर्तते। काव्यस्यात्मा ध्वनिः अत्र आत्मपदस्य विवरणं तत्वशब्देन कृतम्। तो तत्वशब्देन विवरणात् आनंदवर्धनः किं विवक्षति इति लोचने प्रतिपादितं, यत् आत्मशब्दस्य तत्वशब्देन अर्थं विवृण्वानः सारत्वम् अपर शाब्द वैलक्षण्यकारित्वं च दर्शयति। तो तत्वशब्देन विवरणात् एतत् सूच्यते यत् ध्वनि नाम्ना यः अर्थः अस्ति स सारभूतः अर्थः भवति। कस्यचित् पदार्थस्य सारभूतः अंशः यः भवति तत् तत्वशब्देन उच्यते कि अत्र इदं तत्वम, इसका तत्व यही है, तो सारा। तो ध्वनि शब्द वाच्ये अर्थे तत्व शब्देन सारत्वं सूचितम्। अपरम किम सूचितम, तो अपर शाब्द वैलक्षण्यकारित्वं सूचितम्।
तो अपर शाब्द वैलक्षण्यकारित्वम कुत्र अस्ति? नहीं, हाँ, ध्वनौ, ध्वनि शब्द वाच्ये वस्तु प्रधान व्यंग्ये वर्तते अपर शाब्द वैलक्षण्यकारित्वम। अस्य शब्दस्य विग्रहः यदि क्रियते तर्हि वैलक्षण्यम यः करोति। तो वैलक्षण्य शब्दस्य अत्र द्विधा अर्थः कृतः। भेद रूपः अर्थः कि भेदम करोति, भिन्नत्वम करोति। अपरः अर्थः चमत्कारम करोति। अत्र प्रश्नः भवति ध्वनि नाम्ना उच्यमानः अर्थः कुत्र वैलक्षण्यम करोति? काव्ये। किम स्वस्मिन् करोति? तो काव्ये, काव्यम यत् वर्तते तम तत् काव्यम ध्वनिः एव भिन्नति व्यावर्तयति। हाँ, अपर शाब्देभ्यः व्यावर्तयति। अपराणि यानि शास्त्राणि सन्ति तत्र ध्वनिः न भवति, और येषु यत्र शब्दार्थ युगले ध्वनिः भवति तत् शब्दार्थ युगल रूपम काव्यम अपरेभ्यः शब्द संबंधिभ्यः शास्त्रेभ्यः भिन्नम ओ वर्तते इति अस्य तात्पर्यम्। पुनः रसध्वनिः अपि यत्र प्रतिपादितः मधुरिपुः इति शब्देन कि वीररसः अत्र ध्वन्यते इति। अग्रे उक्तम ध्वनि संगीतः जः अर्थः स अर्थस्तु अस्ति यतो हि सकल विद्वन् जनः मनःसु स प्रकाशमानः वर्तते। स अस्ति ये केचित् कथयन्ति नास्ति तर्हि सत्वम असत्वम इति धर्मद्वयं वर्तते। धर्मयोः संशयः भवति तदैव यदा धर्मी तत्र भवति। तो धर्मी यः वर्तते ध्वनि शब्दवाच्यः अर्थः तत्र संशयः नास्ति, अपितु तत्र संशयः धर्मस्य भावस्य अभावस्य अथवा ध्वनि शब्देन बोध्यः यः अर्थः स प्रतिपादितेषु अलंकारादि भेदः तत्र अस्ति अथवा नास्ति। अलंकारादि भिन्नत्वं ध्वनि तत्वे अस्ति अथवा नास्ति।
एतत् प्रतिपादितं कि विप्रतिपत्ति स्थानं यद् भवति, विप्रतिपत्तेः आश्रयः यः भवति स वस्तुतः असत् न भवति, सत्येव धर्मिणी धर्म मात्र कृता विप्रतिपत्ति भवति। अनेन ध्वनि विषये प्रमाणं दर्शितम्। किंच बुधैः इत्यत्र बहुवचनं वर्तते, तो बहुवचनेन एतत् सूच्यते यत् ध्वनिः अस्ति, ध्वनिः सद्भावे बहुवचनं तत्र प्रमाणम्। यतः अनेके बुधाः ख पुष्पवत् असंतम अर्थम न प्रतिपादयन्ति। बहुवचनम दत्तम और बहुवचनस्य व्याख्या कृता परंपरया कि बुधैः इति कथनेन एतदपि भवितुं शक्नोति कि आनन्दवर्धनः स्वकाले यावन्तः बुधाः सन्ति तान् एकीकृत्य वक्तुं प्रेरयति। भवन्तः वदन्तु ध्वनिः अस्ति, तो तस्मिन्नेव काले नास्ति अपितु सुदीर्घा परंपरा वर्तते। अतः काव्यस्य यत् तत्त्वं वर्तते, यस्य ध्वनि संज्ञा क्रियते, स ध्वनि संगीतः अर्थः मत्तः आनन्दवर्धनात् प्रागपि आसीत्, अस्ति, भविष्यति च। एकेन द्वाभ्यां च मतस्य अर्थस्य अपलापः कर्तुं शक्यते, परं यदा परम्परया कश्चित् अर्थः निश्चीयते तस्य अर्थस्य सत्तायाम् अपलापः न संभवति इति तत्र दृढीकृतं बहुवचनेन। बहुवचनेन। अस्तु। और बहुवचनस्यैव अभिप्रायः वृत्तौ परम्परया इति शब्दं संयोज्य कृतम्, अति स्पष्टीकृतं तत्र। अस्तु, धन्यवादः गुरुजी। शब्दपदार्थकत्वे हि ध्वनिसंगीतः अर्थः इति का संगतिः? तर्हि तत्र संगतेः अभावः दर्शितः। तर्हि तत्रैव यदि ध्वनिपदे एव तत्र शुभभावे यदि कृतं काव्यस्य आत्मा संगीतः ध्वनि इति यदि एवं भवति चेत् तर्हि उक्तं स्यात्। माने यदि शुभभावं कृत्वा यदि काव्यस्य आत्मा ध्वनि इति संगीतः इति यदि भवति चेत् तर्हि वरं भवति, नाम तत्र तथैव निर्देशः कर्तव्यः। किमिति तात्पर्यं न बुद्धम् अस्य मन्थनस्य। तात्पर्यम् एतद् वर्तते, इति शब्दः तत्र अस्ति, तर्हि इति शब्देन यदि ध्वनि शब्दः परामृश्यते तर्हि ध्वनि शब्दे विभक्तिः न स्यात्। ध्वनि शब्दः अनुकरणं भवति, तो अनुकार्यानुकरणयोः अभेदः यदि स्वीक्रियते तर्हि ध्वनिरिति विभक्तिः तत्र न स्यात्। यदि इति शब्दस्य ध्वनिपदेनैव सम्बन्धः स्यात् तदा। अतएव उक्तम् इति इत्यनेन वाक्यार्थः परामृश्यते। अग्रे कथयति परम्परयेति तस्यैव अभिप्रायं प्रतिपादयति।
अविच्छिन्नेन प्रवाहेन तैः एतत् उक्तम्। तैः बुधैः एतत् उक्तम् यत् काव्यस्य काव्यस्य तत्त्वं यत् वर्तते तत् काव्यस्य तत्त्वं ध्वनि अस्ति। अर्थात एवं वक्तुं शक्यते कि ध्वनि शब्द बोध्यः अर्थः काव्यस्य आत्मा अस्ति, मने काव्यस्य तत्त्वं वर्तते। ध्वनि शब्द बोध्यः अर्थः काव्यस्य तत्त्वम् अस्ति। सारभूतं तत्त्वं वैलक्षण्यकारी तत्त्वं वर्तते इति तैः बुधैः उक्तम्। परंपरया इति शब्दस्य व्याख्यानं करोति लोचनकारः कि परंपरा का भवति? अविच्छिन्नः प्रवाहः। मध्ये यदि विच्छेदः भवति तदा सा परंपरा वक्तुं न शक्यते कि मध्ये एषा परंपरा विच्छिन्ना। तो विच्छिन्ना तर्हि परंपरा नास्ति। तो अविच्छिन्नेन प्रवाहेण एतत् उक्तम्। तर्हि प्रश्नः भवति कुत्र उक्तम्, कस्मिन् ग्रन्थे उक्तम्? भवतः ध्वन्यालोक ग्रन्थतः पूर्वं कश्चिदपि ग्रन्थः न उपलब्धः यत्र एतत् लिखितं वर्तते। तर्हि कथयति विनापि विशिष्ट पुस्तकेषु विनिवेशनात् परंपरायाम् एतत् वर्तते। क ख इति अस्माभिः वर्णः उच्चार्यते तो एवं विधम् एव उच्चारणं भवति इति कुत्र पुस्तके लिखितं वर्तते? पुस्तकेषु तु लिपि एव लभ्यते। उच्चारणं इत्थं कर्तव्यम् इति न लभ्यते। सत्यं। कथं कर्तव्यम्? तत्र तु परंपरा एव, परंपरा पातिनः ये सन्ति ते एव उच्चारणं कृत्वा बोधयन्ति कि अयं वर्णः ईदृशः यः वर्तते स क इति शब्देन क इति उच्चारणीयः, क ख इत्यादि। तत्र परंपरा एव, परंपरा प्रधानं कारणं कस्यचित् पदार्थस्य सत्वे भवति। तो पुस्तकं तु न रचितं तैः। पुस्तक रचना या वर्तते, बहवः विद्वांसः सन्ति, बहून् विचारान् प्रतिपादयन्ति, वदन्ति, किन्तु तैः पुस्तकं न लिखितं। तैः यत् परंपरया श्रुतं, तो बहवः तादृशः विद्वांसः ये वदन्ति अयं सिद्धान्तः ग्रन्थेषु न लभ्यते, परंपराया लभ्यते। तो एवं परंपरा प्राप्तम। गुरुजी, परंपरया प्राप्तस्य अर्थस्य प्रामाण्ये शंका कदाचित् भवति। यतोहि परंपरायां यदि कश्चित् असदपि अर्थः आगतः, यावत् तस्य अग्रे आगामिनि काले बाधः न भवति तावत् सर्वे इदं प्रामाणिकं तत्त्वम्, अयं प्रामाणिकः अर्थः इत्येव निगदन्ति।
यतोहि परम्परायां प्राप्तः। परं परम्परया प्राप्तस्य अर्थस्य कदाचित् बाधः अपि भवति उत्तरकाले। तदा अयं प्रश्नः यत् परम्परा प्राप्तस्य अर्थस्य प्रामाण्ये शङ्का कर्तुं शक्यते न वा? तो बाधः यैः क्रियते तत्र बाधः यः अस्ति तत्रापि बाधं स्वीकुर्वतां काचन परंपरा अस्ति अथवा नास्ति। मया उच्यते कि मया एतत् तु न ज्ञातम् अतः एतत् नास्ति, एतत् मया न अनुभूयते। परंपरया वदन्ति कि अमेरिका देशः वर्तते, अहं साक्षात् चक्षुषा न दृष्टवान्, मया न शक्यते। परम् अहं तथा वदामि, पृथिव्याः मानम् इयदस्ति इति 200 वर्षपूर्वं केनचित् प्रतिपादितं, तदेव मानं सदिति जनाः मन्यन्ते स्म। इदानीं केनचित् प्रबलेन प्रमाणेन तत् मानम् अन्यद् दीयते केनचित् प्रत्यक्षेण प्रमाणेन प्रबलेन प्रमाणेन। तर्हि पूर्वदत्तः अर्थः असद् भवति, परं दत्तः अर्थः सद् भवति, तथा वदामि। न अस्तु, प्रमाणस्य प्रामाण्यं कस्य अधीनं? प्रमाणस्य यत् प्रामाण्यं वर्तते तत् कस्य अधीनं? तत्र अनुभवः एव प्रमाणम्। अनुभवः एव प्रमाणम्। तो बहुभिः तथा अनुभूतं तेषाम् अनुभवः तत्र प्रमाणं वर्तते। भवादृशाम् अन्येषां यदि अनुभवः नास्ति तो भवद्दृष्ट्या तत् अप्रमाणं भवतु। तत्र एकं लिखितं वर्तते क्षेमराजस्य अस्ति, यत्र उक्तं कि शिवः अस्ति, अत्र प्रमाणं किम् अस्ति? तर्हि उत्तरं पृष्टं कि प्रमाण विषये प्रश्नं कः करोति? यः मां पृच्छति अद्वैते अत्र प्रमाणं किम्, तो कः पृच्छति इति अहं ज्ञातुम् इच्छामि। प्रश्नकर्तुः पृष्ठभूमिः। हाँ, तर्हि यः पृच्छति स एव शिवः। यस्य प्रामाण्येन उत्तमं समाधानं। हाँ, यस्य प्रामाण्येन प्रमाणानि प्रामाण्यवन्ती भवन्ति, तो सः अस्ति तस्य विज्ञातारं वा अरे केन विजानीयात्। विज्ञाता यः अस्ति तं विज्ञातारं केन कश्चित् जानीयात्। तो प्रमाणानि एतानि जानि लौकिकानि सन्ति, सर्वाणि व्यभिचरन्ति। बहवः वैज्ञानिकाः जाताः, केचन एवं सिद्धान्तं स्थापितवन्तः, तदनन्तरं तैः अन्यैः अन्यत् अनुभूतं, पुनः अन्यैः अन्यत् अनुभूतं। तर्हि प्रमाणानां तु व्यवस्था वस्तुतः परिवर्तिता भवति, किंतु प्रमाता यः वर्तते प्रमाता स तिष्ठति। प्रमातुः अभावः न भवति। हाँ, नहीं, अंधानां हस्ति दर्शनवत्। तो अनेके अंधाः, तो अंधानां परंपरा वर्तते। सम्यक्। हाँ, तर्हि कश्चित् उक्तवान् रज्जुतुल्यः हस्ति भवति, एवं भवति, किंतु समेषां यदि मतस्य ऐक्यीकरणं भवति तदा तु हस्तिनः स्वरूपम् आगच्छति न।
अतः एकस्य प्रामाण्यं स्वीकर्तुं न शक्यते यावत् तथा चयन परंपरा न भवति। पूर्वम् आसीत् पुरातनी परंपरा सम्यक् सर्वे दूरे तिष्ठन्तु मध्ये जातं नहीं आलिंगनं कुर्वन्तु हस्तं मेलयन्तु पुनः कोरोना आगात गतः स उक्तवान् नहीं पृथक पृथक एव स्थातव्यम्। हाँ तर्हि पुरातनी परंपरा प्रमाणभूता अस्ति अथवा नास्ति एतद् विचारणीयम्। त एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः इति अस्ति। तर्हि परंपरा प्राप्त विषयेषु प्रामाण्यम् अथवा अप्रामाण्यम् इति निर्णयकारी कश्चित् पदार्थः नास्ति। हाँ नास्ति सर्वत्र व्यभिचारः। अतः भवतां मतं सिद्धं भवति अनया दृष्ट्या अत्र प्रामाण्यं वर्तते। यह वर्तते एकान्तवादः एकं सद्वृत्प्रा बहुधा वदन्ति तत्र एवं जैनागमे अस्ति न अनेकांत अनेकान्तवादः अनेकांतवादः अपि अनेकान्तः वर्तते। तो कुत्रचित् स्थिरता नास्ति। अवश्यम् अवश्यम्। इदं तु सम्यक् वर्तते सर्वं परिवर्तमानं वर्तते। अवश्यम्। तत्र परंपरा समवलोक्यते गोधूम बीजात् गोधूमा एव जायन्ते कदाचिदपि। मध्ये यदि बीजानां संकरः क्रियते तर्हि तत् यत् उत्पन्नं भवति तद् वस्तुतः शुद्धं न तद् भवति तद् भिन्नं भवति। एषा एव परंपरा वर्तते बीजात् वृक्षः वृक्षात् बीजम्। तो विशिष्ट पुस्तकेषु विनिवेशनात् विना अपि विशिष्ट पुस्तकेषु सिद्धांत रूपेण शब्दतः कथनात् विना अपि तैः उक्तम्। न च बुधाः भूयांसः भूयांसः जे बुधाः सन्ति बहवः बुधाः सन्ति ते अनादरणीयं वस्तु आदरेण न उपदिशेयुः। बुधाः बहवः यद् वस्तु निस्सारं वर्तते आदरयोग्यं नास्ति तस्य उपदेशं न कुर्वन्ति। अत्र अतः बुधानां परंपरा एषा वर्तते न तु अंधानां परंपरा वर्तते। अत्र भूयांसः भावे अपि अधिकता वर्तुं शक्यते। नाम ये अधिकतया विद्वांसः सन्ति महान्तः बुधः इति। हाँ भूयान् तत्र संख्यायां बहोर्भू आदेशः भवति तो बहवः विद्वांसः इति उच्यन्ते। माने हाँ संख्यायां माने बहुत्वं तत्र वर्तते। नाम एकः विद्वानद्वयं वा विद्वद्वयं वा कदाचित् निस्सारं वस्तु उपदिशन्ति परं बहवः विद्वांसः तथा न कुर्वन्ति। अतः संख्यायां तत्र अभिप्रायः। और बुधा सन्ति तो ये बुधा सन्ति ते मिथ्या न वदन्ति यद अनुभवन्ति तदेव। अन्यथा तो बुधत्वं तदानीं पराहतं भवति आप्तत्वं नश्यति यदि रागादिवशात् तथा कुर्वन्ति। और एतत् तत्त्वम् आदरेण उपदिष्टं वर्तते। अत्र केचन वदन्ति कि आनंदवर्धनः मिथ्या वदति कि का परंपरा आसीत् अत्र परंपरायां किं प्रमाणं वर्तते इति। तो अनेके वदन्ति किन्तु यदि ये वदन्ति तेषां वचनं प्रामाण्यं तेषां वचने प्रामाण्यम् अस्माभिः स्वीकरणीयम् अथवा आनन्दवर्धनस्य वचने प्रामाण्यं स्वीकरणीयम् इति तु अस्मासु वर्तते। एकः आचार्यः वदति अयमपि आचार्यः यदि मिथ्या वदेत्
तस्य तस्य आधारः इदानीं यावत् न भवेत्। तर्हि विद्वत्सु विद्वत् परम्परायामेव आदृतः वर्तते। एवं तत् आह तो एतद् यत् उक्तं न अवतरणवाक्यम् आसीत् अग्रिम वचनस्य परंपरया हाँ परंपरया इत्यस्य इति तु पूर्वम् उक्तं बुधानां परंपरया वर्तते और किंतु अत्र तदपि संबद्धं वर्तते परंपरापि हाँ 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 तत् आह सम्यक् आम्नात् पूर्वः इति कि पूर्वं समाम्नातः पूर्वम अभ्यस्तः मनाई अभ्यासे वर्तते धातु तो अभ्यासः परंपरया भवति इदानीं न समाम्नातः इदानीं न अभ्यस्यते मद्वचनात् सर्वैः एवं न उच्यते कि काव्यस्य आत्मा ध्वनि पूर्वं मत्तः पूर्वम् अपि एतद् आम्नातम् तो पूर्व ग्रहणेन इदं प्रथमता अत्र न संभाव्यते। इदं प्रथमता कि मयेव इदम् उच्यते इदं प्रथमा वाक् अस्ति काव्यस्य आत्मा ध्वनिः इति पूर्वग्रहणेन न संभाव्यते। त इत्याह इति व्याचष्टे केचन बहवः शब्दाः सन्ति यथा समाम्नात् पूर्वः उच्यते अस्माभिः अपि पठित पूर्वः अयं ग्रन्थः पठित पूर्वः तत्र व्याकरण दृष्ट्या काचित् समस्या भवति किंतु प्रयोगे वर्तते अतः तदर्थं सूत्राणि निर्मातव्यानि व्याकरणस्य क्षेत्रं सीमितं वर्तते प्रयोगाः अनेके सन्ति। भूतपूर्वः इति तु भवति कि पूर्व शब्दस्य पूर्वनिपातः भवति भूतपूर्वे चरट इति पाणिनिना लिखितं लेकिन प्रयोगः एव दर्शितः मतलब पाणिनेः प्रयोगः अस्ति तथैव भूतपूर्व शब्दः सिद्धः। तथैव यदि समाम्नात् पूर्वः इति शब्दः वर्तते तर्हि पूर्वं समाम्नातः इति सेत्स्यति। अत्र पुंस्त्वं ध्वनिपदम् आश्रित्य लिखितं वा किम हाँ हाँ हैं काव्यस्य आत्मा ध्वनिः इति हाँ यः हाँ समाम्नातः हाँ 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 तर्हि तो ध्वनि अथवा आत्मा उभयत्र तो पुल्लिंगत एव वर्तते। यतोहि इति पदं तत्र वाक्यार्थपरामर्शकत्वेन हाँ हाँ तो ध्वनि काव्यात्मा इति हाँ इति समाम्नात पूर्वम् इति वक्तव्यं किम काव्यस्य आत्मा ध्वनिः हाँ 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 एवं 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 इति समाम्नात पूर्वम् इति वक्तव्यं। हाँ हाँ तर्हि ध्वनिं स्वीकृत्य ध्वनिः यः वर्तते मने ध्वनि शब्दार्थः यः वर्तते स काव्यस्य आत्मा अस्ति मने काव्यस्य तत्त्वं यत्र वर्तते। अर्थपरामर्शकत्वेन हाँ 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 तो अर्थः वो हाँ तदेव न अन्यथा तो इति शब्दः यदा भवति तथा नपुंसकलिङ्गं भवति। सामान्ये नपुंसकं भवति प्रायः चयस्तुषामित्यवधारितं पुरः अवधारितं पुरः अवधारितं। हाँ तो अत्र वाक्यार्थ परामर्शकः अवश्यं तदेव तदेव पुल्लिङ्गनियामकः हाँ नियामकम्। हाँ अत्र रहस्यद्वयं वर्तते। किमिति? हाँ
देवदत्तः पचति, अवश्य। यह अच्छा है। तो यह के लिए यहाँ हम क्या प्रयोग करेंगे? ये इदम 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 साधु। इदम साधु। तर्हि उच्यते इदम किमर्थम? यतोहि सामान्य नपुंसकम। सामान्य नपुंसकम विशिष्ट हाँ। विशेषः कश्चित् पदार्थः तत्र न इतीर्यते, अतः सामान्ये नपुंसकलिङ्ग प्रयोगः। मृदु पचति स्तोकम पचति इतिवत्। हाँ। किंतु क्वचित् पुल्लिंगः भवति, यथा अत्रैव समाम्नात् पूर्वः इति ध्वनिः, ध्वनि शब्दे पुंस्त्वं यत् वर्तते तदादाय कृतम्। तो अत्र परंपरा प्राप्तम् एव वदामि, अत्र नियमः क्वचित् नास्ति। तो अवश्यम् अवश्यम्। तो पूर्वं चर्चा जाता बहुत्र अध्ययन काले, तो बहवः विद्वांसः वदन्ति यत् वैयाकरणानां मते व्यापारस्य प्राधान्यं भवति। तर्हि मुख्य विशेष्य व्यापारः भवति। देवदत्ता भिन्न कर्तृकः पाकः या पचनम, तो क्रियायाः किमपि लिंगम न भवति। क्रिया या वर्तते तो क्रियायाः लिंगम न भवति, यतः सामान्य इति नपुंसकं कृत्वा इदम उच्यते। तो इदम पदेन परामृश्यते देवदत्ता भिन्न कर्तृकं पचनम पाकः। तो क्रिया परामृश्यते। सर्वनामना प्रधानस्य परामर्शः भवति, तो क्रिया एव तत्र प्रधान भूता भवति वाक्यार्थे। किंतु यदा न्यायमतः मतं स्वीक्रियते तदा तो प्रथमान्तार्थस्य प्राधान्यं भवति, अतः प्रथमान्तार्थस्यापि लिंगम भवितुम अर्हति। अयं शोभनः। तो उभयत्र प्रयोगाः लभ्यन्ते, अतः एकेनैव शास्त्रेण तथा वक्तुं न शक्यते। व्याकरणस्यापि महत्त्वं वर्तते। एवं हाँ, इदम साधु इत्यनेन व्याकरणे तु कार्यं सेत्स्यति, परं न्याये यत्र प्रथमान्तार्थ मुख्य विशेषकः शब्दबोधः तत्र न कार्यं सेत्स्यति, अतः तत्रापि द्रष्टव्यम्। हाँ, तत्र तु इदं शब्देन तत्र क्रिया परामृष्टुं शक्यते। कथम्? अवश्यम् अवश्यम्। अतः अयं शोभनः इत्यपि प्रयोगः साधुरेव। अत्र अयं पदार्थेन कश्चित् अन्यः विशेष्यः अपि मनसि। हाँ, अयं वाक्यार्थः पाककर्ता देवदत्तः। पच्यमानः पाककर्ता देवदत्तः। तदेव न भवति देवदत्तः पचति, अग्रे उच्यते स गच्छति। तो सः अत्र इत्यनेन देवदत्तः एव न परामृष्टः। तर्हि व्याकरण मते तो देवदत्तः तत्र क्रियायां गुणीभूतः। अवश्यं व्यापारे। हाँ, तर्हि स इति पदेन तस्य परामर्शः कथं कर्तुं शक्यः? अवश्यम् अवश्यम्। ध्वनिः इति उक्तः वक्तुं शक्यते वा? अरे ध्वनिः इति उक्तः तु भवति वा? तर्हि मन्थनेन त्वं गच्छ। ध्वनिः इति वाक्यार्थः उक्तः। हाँ, तो वाक्यार्थः यदि गृह्यते तर्हि इति वाक्यार्थः उक्तः, तो वाक्यार्थः तत्र ग्राह्यः। तत्र तो प्रथमान्तार्थः अपेक्षितः वर्तते कुत्रचिदपि। न्यायमते तु प्रथमान्तार्थः भाववाच्ये न भविष्यति, किंतु कर्मवाच्ये कर्मणि भविष्यति। स प्रथमान्तार्थः तो स एव ग्राह्य विशेष्यत्वेन स एव ग्राह्य। देवदत्तेन तण्डुलः पच्यते, तो तण्डुलः एव तत्र मुख्य विशेष्यः। तो अस्तु, तो व्याचष्टे सम्यग् आसमन्तात् मनातः प्रकटितः इत्यनेन। अग्रे वर्तते
तस्य तस्येति वदति। हाँ, तस्येति इति अनुकरणं वर्तते वृत्तौ विद्यमानं यत् तस्य इति पदं वर्तते, और तस्य अग्रे यत् अस्ति तस्य सकल जनमनः प्रकाशमानस्य। तस्य इति कथनेन सूच्यते यत् बुधैः परंपरया सह समाम्नातः वर्तते, चमत्कारी तत्वं वर्तते, काव्यस्य शास्त्रान्तरात् भेदकं तत्वं वर्तते, तत्त्वं ज्ञातुं प्रयत्नः कर्तव्यः कि स ध्वनिनामा पदार्थः कः वर्तते। तो यस्य अधिगमाय प्रत्युत वैपरीत्येन यतनीयं स नास्ति इति कथनं न समीचीनं। तत्र अभावस्य संभावनापि नास्ति, अभावस्य संशयः अपि न भवति, उत्कटकोटिकः संशयोऽपि नास्ति, अभावस्य संभावना का भवितुम् अर्हति। तो परंपरया यत् काव्यात्म तत्वं ध्वनि शब्दवाच्यं वर्तते, तस्य अभावं केचन वदन्ति। अतः वयं किं कुर्मः, मूढानां सूर्यस्य अस्तित्वेपि संदेहः भवति अंधानां कि नास्ति सूर्यः इति। अतः किं कुर्मः, अपारं मौर्ख्यम् अभाववादिनाम् इति। मूर्खतायाः सीमा नास्ति तेषां, कि परंपरा प्राप्तम् अपि कथयन्ति एतद् नास्ति। पाक्षिकं वचनम् एतत् प्रतिभाति आचार्याः। इदं पाक्षिकं वचः प्रतिभाति। कथं प्रतिभाति पाक्षिकं वचनम्? अपारं मौर्ख्यम् इति। अपारं मौर्ख्यम् अस्ति अभाववादिनां। वस्तुतः अभाववादी अपि कः अस्ति? आनन्दवर्धन एव वर्तते। तर्हि अभाववादी यदा स भवति तदा तस्य मौर्ख्यम्। तो काव्यस्य तत्त्वं यत् वर्तते तस् ध्वनि शब्दस्य अर्थः अस्ति। ध्वनि शब्देन तत्त्वं कथयितुं शक्यते। व्याकरण सरणिम् अनुसृत्य एतदेव अस्ति। अग्रे कथयति, न च अस्माभिः अभाववादिनां विकल्पाः श्रुताः, कि कश्चिदपि अस्मान् प्रति, मने माम आनन्दवर्धनं प्रति आगत्य न उक्तवान् कि ध्वनि नास्ति भोः इति कश्चिदपि विरोधं न कृतवान्। अस्माभिः अभाववादिनां विकल्पाः न श्रुताः, किंतु संभाव्य दूषयिष्यन्ते, कि तेषां विकल्पाः। तो विकल्पः विकल्पः एव भवति यः शब्द ज्ञानानुपाती भवति, यह इंद्रिय ग्राह्यः बाह्य सत्ता यस्य न भवति। यथा शशशृंगम, तो शशशृंगस्य ख पुष्पस्य सत्ता, तो सत्ता ज्ञानानुपाते वस्तु शून्यः। तो शब्द ज्ञानेन उत्पतनशीलः यः अर्थः भवति
बुद्धौ असौ विकल्पः अस्ति, तब ते विकल्पाः अस्माभिः न श्रुताः, ज्ञाताः इत्यपि वक्तुं शक्यते, किन्तु तेषां यत् विकल्पाः सन्ति ते वचनद्वारेण न प्रतिपादिताः, अतः विकल्प प्रतिपादिकानि वचनानि मया न श्रुतानि, किन्तु संभाव्य दूषयिष्यन्ते। अतः परोक्षत्वं वर्तते, जगदुः इति वर्तते परोक्षत्वं। तत्र वाक्य प्रयोक्ता यः वर्तते तस्य परोक्ष विषयता यदि भवति तत्र तदा लिट् भवति रामो रावणं जघान इति यदि मया उच्यते त राम कर्तृकं रावण कर्मकं यत् हननं वर्तते तत् मम प्रत्यक्षं नास्ति। तो वक्तुः अपेक्षया परोक्षत्वम् अत्र लिट् लकार प्रयोगे विवक्षितं भवति। अतः आनंदवर्धनः वदति कि ते जगदुः अर्थात ते मया कथयन्तः न दृष्टाः, यतो हि स्वयं उद्भाविताः ते सन्ति। अतः परोक्षत्वं तो परोक्षत्वस्य तत्र संगतिः कृता, अभाववादिनः अनेन न दृष्टाः। गुरुजी, असदर्थे लिट् प्रयोक्तुं शक्यते वा? असदर्थे किं बाधकानि यदि वचांसि न स्युः, बाधकानि वचांसि न सन्ति, तथा कथं प्रयोगः? लिङ्गः प्रयोगः कदाचित् साधु स्यात्। लिङ्गः किं यदि ते एवं वदिष्यन्ति, लिङ्गः प्रयोगः साधु स्यात्, यतो हि अयम् असदर्थः न केनचिदपि उक्तं यदि ध्वनिः नास्ति। असदर्थे लिटः प्रयोगः न लिटः शब्दस्य प्रयोगस्तु असदर्थेऽपि भवति। असदर्थः इत्यस्य कः अभिप्रायः एवं ज्ञातव्यं, शब्देन यः अर्थः बोध्यते तस्य अर्थस्य यदि बाह्य जगति शून्यता भवति तदा उच्यते अयम् अर्थः असन्। तो इंद्रिय ग्राह्यत्वा भावात् तत्र उच्यते तस्य सत्ता असत्ता। किंतु बुद्धौ तु अर्थः आगच्छति न, बौद्धस्तु अर्थः अस्त्येव, अन्यथा शब्दस्य प्रयोगः कथं स्यात्? तो असत्वं नास्ति तथा। यावन्तः सर्वे शब्दाः ते सर्वे वक्तुः बुद्धौ संस्कार रूपेण स्थितम् एव पदार्थं स्मारयन्ति। परोक्षत्वं कथं सिद्ध्यते तेषां? यथा केचन जनाः ध्वनिविरोधं कुर्वन्तः यदि दृश्यन्ते बुद्धौ अपि, न बुद्धौ एव, बुद्धौ तत्र तु परोक्षता नास्ति, तत्र परोक्षता एव न भवति। हाँ, तत्र तु परोक्षता एव वर्तते। अतएव आचार्यस्य मनसि केचन जनाः मनसि एव दृष्टाः खलु विरोधं कुर्वन्ति। मनसि विरोधं कुर्वाणः दृष्टाः, तर्हि तत्र विरोध दर्शनं यत् वर्तते तत् किं प्रत्यक्षं वक्तुं शक्यते? नहीं वक्तुं, प्रत्यक्षस्य परिभाषा वर्तते न लोकसम्मता। इन्द्रियार्थ सन्निकर्षं जन्यं ज्ञानं प्रत्यक्षम्। इंद्रियजन्यमेव खलु बुद्धिस्थः पदार्थः यदा ज्ञायते तदा इंद्रियजन्यमेव। न बुद्धिस्थः पदार्थः इंद्रियजन्यः न भवति। यदा अत्र अश्वः इति उच्यते मया, तो अश्वस्य उपस्थितिः बुद्धौ जाता, परं प्रत्यक्षं नास्ति। शब्देन उपस्थितः स अश्वः, भवतः इंद्रिय सन्निकर्षेण न उत्पन्नः, इंद्रिय गोचरः स नास्ति। तो ये संस्कार रूपेण स्थिताः सन्ति ते एव शब्देन बोध्याः भवन्ति।
अतएव उक्तं वर्तते यत् यदि बाह्याः पदार्थाः तान् पदार्थान् एव आदाय यदि शब्दस्य अर्थवत्ता स्वीक्रियते तर्हि बन्ध्या पुत्रादीनां प्रातिपदिक संज्ञा एव न स्यात्। तर्हि बन्ध्या पुत्रः याति इति न स्यात् तत्र। अवश्यम् अवश्यं बौद्धार्थमेव आदाय भाषा चलति। भाषा जा भवति बौद्धम् एव अर्थ। अतएव उक्तं न संकेत सहायः एव अर्थः। तो संकेत ज्ञानम यदि श्रोतुः अस्ति तदेव संकेत सहायः एव शब्दः अर्थविशेषं प्रतिपादयति। हाँ एवं शब्दः। हाँ तो संकेत ज्ञानेन सह शब्दः यदि श्रुतः तदेव उपस्थितिः। और यदि संकेतः पूर्वं ज्ञातः वर्तते तदा तो एतत् निश्चितं यत् संस्कार रूपेण स अर्थः तत्र वर्तते। अवश्यम् अवश्यम्। एकः बुद्धिस्थः पदार्थः एकः लौकिकः। तर्हि एतयोः अभेदः वक्तुम् अर्हति अथवा भेदः एव वक्तुं योग्यः? यतोहि भेदः वर्तते न। यतोहि अहं मन्थनं जानामि एकवारं पुनः यदा स्मरणे योः आगच्छति स भिन्नः पदार्थः एवं वक्तुं। हाँ एवं बौद्धः तु पृथक् वर्तते, बुद्धिस्थितः स वर्तते। तर्हि स एव ज्ञातः इति प्रत्यभिज्ञायाः विषयः कथं? किं तो तत्रापि ज्ञानमेव न, तत्र तु ज्ञानमेव न वर्तते। तो कदाचित् बाह्ये जगति कश्चित् पुरुषः दृष्टः तस्य संस्कारः मनसि वर्तते। तदनन्तरं कतिसुचित् कालेषु गतेषु स एव दृष्टः। तर्हि यः दृश्यते इंद्रियार्थ सन्निकर्ष विषयः यः वर्तते स तु प्रत्यक्षः। किन्तु तेन सह पूर्वकालावच्छिन्नः यः अर्थः प्रतीयते स तु तत्र वर्तते स्मरणात्मकः। हाँ एवं अस्त्येव। बौद्धेन जलेन पिपासा शमयितुं न शक्यते। यदि पिपासितः कश्चित् वदति तदा मया उच्यते जलं जलं, तो जलस्य ज्ञानं भवति किन्तु पिपासा न भवति। तो सर्वेषां बाह्यानां पदार्थानां पृथक् कार्यं वर्तते, आन्तराणां पदार्थानाम् अन्यत् कार्यं वर्तते। आन्तराः पदार्थाः ये भवन्ति तेष्वपि अर्थक्रियाकारित्वं भवति। यदि केनचित् उच्यते कि स भवतः अस्ति, सर्पः आगतः अथवा स निष्फलः जातः, तदानीं तो दुःखं भवति श्रुत्वा। तो बौद्धः एव पदार्थः तत्र तो अर्थक्रियाकारिता उभयत्र वर्तते। तो एतदेव उक्तम्। एवं अतः परोक्षत्वं दत्तम्। तब परोक्षत्वं दत्तं तत्र भूतत्वम् अपि वर्तते। तर्हि विकल्पेषु भूतकालिकता वर्तते, भूतकालावच्छिन्नाः विकल्पाः। तर्हि भूतत्वस्य कः अभिप्रायः? यः पदार्थः न भूतः, न बाह्ये जगति भूतः न आंतरे जगति भूतः, तस्य निराकरणं कर्तुं न शक्यते। यः पदार्थः निराक्रियते तस्य सत्ता अपेक्षिता भवति। बाह्ये जगति यदि घटः अस्ति तो घटस्य अपसारणम् आनयनं वा भवति। एवं बुद्धौ यदि कश्चित् पदार्थः स्थितः वर्तते तस्य एव अपसारणं कर्तुं शक्यते। तो बुद्धौ एव यदि प्रेतः समायातः कि प्रेतः अस्ति इति यस्य दृढ़ा मतिः वर्तते,
और तेन स पीड़ितः भवति तो प्रेतः तस्मात् अपसारणे या नहीं प्रेतः तत्र न तिष्ठति यत्र हनुमान चालीसा पठ्यते तो प्रेतः न भवति तो अनेन ज्ञानेन दृढ़ेन विश्वासेन असौ अपसार नियः। हाँ हाँ तो एतदस्ति तो न च भविष्यद् वस्तु दूषयितुं योग्यं नास्ति अनुत्पन्नत्वादेव जः अनुत्पन्नः एव वर्तते स दूषयितुं कथं पदार्थः शक्यते। यदि कश्चित् कथयेत् नहीं बाह्य जगति यत् नास्ति बुद्धो आरोपितम यदि भवति तत्तु दुष्यते तदा कथम उक्तं भवता कि अनुत्पन्नः न दुष्यते बाह्य जगति तु स अनुत्पन्नः अस्ति पदार्थः बुद्धो आरोपितः वर्तते तर्हि कथयति कि तर्हि भवतः महत् मौर्ख्यं सिद्ध्यति कि बुद्धौ यदि आरोपितम तर्हि बुद्धौ सिद्धम एव न जी तो बुद्ध्यारोपितत्वादेव तत्र भविष्यत्वस्य हानिः भवति। बुद्धौ अपि यः पदार्थः वर्तते स सिद्धः अतः सिद्धे पदार्थे भविष्यत्वं न भवति। केवलं व्यवहारे कथ्यते कि कस्यचित् पिता प्रदेशं गतः पिता तु सिद्धः वर्तते किंतु उच्यते पिता ते आगमिष्यति तो आगमिष्यति यस्य अर्थः वर्तते यत् बहिः आगमिष्यति सः न कि बुद्धो आगमिष्यति इत्यर्थः। एवमेव एका उक्ति वर्तते नयर्थः प्रलयं गतः कि न शब्दस्य अर्थः भवति निषेधः तो निषेधः कस्य कर्तव्यः यदि वस्तु अस्ति तर्हि निषेधः कर्तुं कथं शक्यते और यदि नास्ति तदा न शब्दस्य प्रयोगः किमर्थं विद्यमानस्य एव न निषेधः भवति तो नयर्थः प्रलयं गतः तदा सिद्धान्तः प्रतिपादितः कि नहीं बुद्धौ स्थितः यः पदार्थः तस्य पदार्थस्य यदि बाह्ये जगति सत्तायाः अभावः बोध्यः तदा तु न प्रयुज्यते। केनचित् उक्तं तस्मिन् प्रकोष्ठे जलम् अस्ति और तत्र गत्वा बहिः न दृष्टं तो बाह्य सत्ता नासीत् तदा उच्यते जलं नास्ति। अस्य अर्थः वर्तते कि बाह्य जगति जलं नास्ति न तु मम बुद्धौ नास्ति इति। तो एवं हाँ तो भविष्यत्व हानि जाता है। अतः भूतकालस्य उन्मेषात् और पारोक्षात् विशिष्टः अनद्यतनत्व प्रतिभा अद्यतनत्व प्रतिभाना भावाच्च अनद्यतने भूते वर्तते अयम् तो अद्यतनाः एते सन्ति अभाववादिनः इति न तो अद्यतनत्वस्य अत्र भानं न भवति अनद्यतनत्वस्य प्रतिभानं भवति तो अद्यतनत्वस्य अभानाच्च प्रतिभानाभावाच्च लिटा प्रयोगः कृतः जगदूरिति तर्हि एवं अद्य एतावदेव बुद्धौ अपि केचित् वक्ष्यन्ति इति मनसा यदि कश्चित् जानाति तथापि तत्र लिटः प्रयोगः वर्तते वा किं यथा बुद्धौ एवं ज्ञातं कि श्वः कश्चित् पुरुषः अत्र आगमिष्यति तर्हि इति विषयम् आश्रित्य लिटः प्रयोगः योग्यः न तो आगमिष्यति इति तु भवान् भविष्यत् काले वक्तुम् इच्छति किन्तु भूते यदि वक्तुम् इच्छति तर्हि केचन वदिष्येयुः नाम वदेयुः अग्रे ध्वनितत्त्वस्य अभावं केचन जगदुः इति उक्तं तर्हि केचित् वदेयुः इति अपि वक्तुं शक्यते। हाँ तो अग्रे तु तथैव व्याख्यानं लिङ्गाकृतं वर्तते अन्ये ब्रूयुः एतदेवं कृतं वर्तते तत्र लिटः प्रयोगः न योग्यः किं हाँ संभावनायां न भवति संभावनायां लिङ्गः अपि प्रयोगः कर्तुं शक्यते किन्तु अत्र लिटः प्रयोगः यः अस्ति
तस्य व्याख्यानं कृतं कि लिट् प्रयोगस्य रहस्यं किं वर्तते। तर्हि स्वप्ने कदाचित् दृष्टम् अथवा लेखनात् पूर्वं चिन्तितं तत् लिटः प्रयोगः भवति। स्वप्ने हम किल बिललाप। हाँ नहीं अनेन आनन्दवर्धनेन नाम मतत्रयस्य विषये स्वप्ने कदाचित् दृष्टम् अथवा ग्रन्थ प्रारम्भात् पूर्वं दृष्टम् इति कल्पयितुं शक्यते। हाँ तो अस्तु मने ते अभावः लेखनं तु अर्थ प्रतिभानात् अनन्तरम् एव न भवति। तो अर्थ विकल्पायते जाता आनन्दवर्धनेन चिन्तितं यत् ध्वनि तत्त्व विषये एतत् विरोधी रूपेण एते विचारा भवितुम् अर्हन्ति। इदानीमपि लिख्यते तर्हि पूर्वपक्षः भवति न एवं भवति। अस्तु तर्हि गुरुजी प्रणाम। प्रणामः प्रणामः गुरुजी। अत्र किं करणीयम् अस्ति न किञ्चित् भवतु अत्र स्टाप् इत्यादिकं न करणीयं साक्षादेव यदि एण्ड् अपि कुर्मः